कंसोऽथ नारदगिरा व्रजवासिनं त्वाम् आकर्ण्यतीर्णहृदयः स हि गान्धिनेयम् आहूय कार्मुकमगच्छलतो भवन्तम् आनेतुमेन महिनो दहिनाधशायिन् अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममनाः क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरं बभार सोऽयं रथेन सुकृती भवतो निवासं गच्छन् मनोरथगणां स्वैधार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पथि न किञ्चिदव्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयम् किं वक्ष्यते सखलु मां क्वनु वीक्षितः स्यात् इत्थं निनाय सभवन्मयमेव मार्गम् भूयक्रमाददिविशन् भवदङ्घ्रिपूतं वृन्दावनं हरविरिञ्जसुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवापनपङ्कजाक्ष पश्यन्न वन्दद भवद्विहृतिस्थलानि पांसुष्वेष्टद भवच्चरणाङ्गितेषु किं ब्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरला परात्मन् सायं स गोपभवनानि भवच्चरित्रगीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरिदेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयासेत् तावद्ददर्श पशुदोह विलोकलोलम् भक्तोतमागतिमिव प्रतिपालयन्तम् भूमन् भवन्दमयमग्रजवन्दमन्दः ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्दम् सायन्दनाप्लवविशेषविदिक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नादिप्रपञ्चहृतभूषणचारुवेषौ मन्दस्मिताद्रवदनौ स युवां ददर्श दूराद्रथात् समवरुह्य न मन्दमेनमुत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोऽथ गृहं निमेथ नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां निशमय्य वार्ताम् गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनैषीः चन्द्रागृहे किमुद चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तो विलम्बद इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः सर्वत्र गोविन्दनाम संकीर्तनम् गोविन्द गोविन्द।